ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे त्रयोविंशतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोविंशतितमे पाठे अस्माभिः पठितं यत् सर्वादौ तत्र विभाषा सपूर्वस्य इत्यत्र तत्र वृषलस्य पत्नी वृषलपत्नी वृषलपतिः इत्यत्रापि विकल्पेन नत्वं सिद्धं भवति, यथा गृहपतिः गृहपत्नी इत्यादिषु भवति। तत्र उपचारात् इत्थं साध्यते। स च उपचारः यज्ञसंयोगाभावात् उच्यते। उक्तं च भाष्ये तुषजकस्य पत्नी इत्युपमानात् सिद्धम् इति यदुक्तम्, अथवा प्रकारान्तरेणापि तत्र मूले उक्तं यद्वा आचारक्विबन्तात् कर्तरि क्विप् अस्मिंश्च पक्षे पत्न्यौ पत्न्यः इति इयं विषये विशेषः इत्युक्तं। तदनन्तरं प्रत्युदाहरणं दृष्टं। तत्र सपूर्वस्य किं नाम यदा पूर्वपदत्वं न भजते पतिशब्दः तदा इदं न भवति, तदा पति इति शब्दः तथैव भवति। अतः गवां पतिः स्त्री, अत्र पूर्वपदं समासाभावात् गो इति नास्ति, अतः पति इत्यस्य नत्वमपि न भवति शब्दस्य। तदनन्तरं नित्यं सपत्न्यादिषु इति सूत्रं पठितं। सपत्न्यादिः कश्चन गणः, तस्मिन् गणे पठितानां शब्दानां तत्र तेषु गणेषु नाम तस्मिन् गणे पठिताः ये शब्दाः तेषु ये समानादयः यदि पूर्वपदत्वेन भवन्ति तदा पतिशब्दस्य नित्यतया तत्र नत्वं भवति इत्युक्तम्। अतः समानः पतिः यस्याः सा सपत्नी इति एकमुदाहरणं साधितं। ततः एकपत्नी वीरपत्नी इति उदाहरणद्वयमपि साधितं। तदनन्तरं सूत्रं पठितं पूतक्रतोरयीचा इति। तत्र सूत्रस्य अर्थः दृष्टः। अस्य स्त्रियाम् अयि आदेशः ङीप् च भवति इति उक्तं। ततः तत्रैव वार्तिकमपि पठितं। नाम एतत् सूत्रम् इतः अग्रे च विद्यमानं सूत्रद्वयम् आहत्य सूत्रत्रयं यद्भवति, अथवा एषा या त्रिसूत्री भवति सा एषा त्रिसूत्री पुंयोगे एव इष्यते इत्युक्तम्। अतः पूतक्रतोः स्त्री पूतक्रतायी इति तत्र उदाहरणम् अस्माभिः साधितं। तदनन्तरं यया तु क्रतवः पूताः स्यात् क्रतुरेव सा, यया तु क्रतवः पूताः स्यात् पूतक्रतुरेव सा, नाम सा तु पूतक्रतुरेव भवति इति भावः। एवं खलु। अतः यतोहि पुंयोगे एव तत्र एषा व्यवस्था अस्ति। पुंयोगाभावे तत्र अर्थान्तरे सति यत्र पुंयोगः नास्ति तत्र तु इदं न भवति, नाम ऐत्वं न भवति, ङीप् च न भवति। ततः अग्रिमं सूत्रम् अस्माभिः पठितं वृषाकप्यग्निकुसिदानामुदात्तः इति। अस्य अर्थः दृष्टः। येषाम् उदात्तः अयि आदेशः स्यात् ङीप् च इति पठितं। तस्य उदाहरणं दृष्टं। वृषाकपेः स्त्री वृषाकपायी इति। तत्र हरविष्णु वृषाकपी इत्यमरः इति अपि तत्र अस्माभिः दृष्टम्।
ततः अनन्तरं वृषाकपायी श्रीगौर्योः इति च, नाम उदाहरणस्य कोशप्रामाण्यं पूर्वकं तत्र उपस्थितिः अथवा प्रदर्शनं कृतं ग्रन्थकारेण। अग्नायी इति रूपं साधितं, तदनन्तरं कुत्सायी, कुसितायी, कुसिदायी इति रूपं साधितं। ततः कुसिदशब्दः ह्रस्वमध्यः न तु दीर्घमध्यः, नाम काशिकादिषु ग्रन्थेषु कुसीद् इति सकारः दीर्घेकारयुक्तः दृश्यते, यः सः नास्ति, तत्र ह्रस्वः एव इकारः अस्ति। तत्र किं कारणं, कथं तत्र काशिका ग्रन्थस्य अथवा वृत्तिग्रन्थस्य अन्तः विरोधः भवति, तच्च अस्माभिः व्याख्यायां संयुक्ति पठितमेव। ततः सूत्रम् अस्माभिः आरब्धं मनोरौवा इति। इदं सूत्रं तत्र अस्माभिः अस्य प्रकृते किं किम् अनुवर्तते, अस्य सूत्रस्य पदच्छेदः च कः भवति इति अस्माभिः पठितं। सूत्रार्थस्तु अद्य पठनीयः अस्ति, अस्मिन् पाठे अग्रे पठनीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्: कुसिदशब्दः ह्रस्वमध्यः न तु दीर्घमध्य इति। दीर्घमध्यत्वे हि लघावन्ते इति मध्योदात्ततया शिष्टस्वरेण दकारात् अकारस्य अनुदात्ततया तत्स्थाने ऐकारस्य अनुदात्ततया एवं आयाकारस्य अनुदात्तत्वापत्या तन्निवृत्त्यर्थं तत्राप्युदात्तग्रहणस्य आवश्यकत्वात् उदाहृतवृत्त्यादिग्रन्थविरोधः स्पष्टः एव इति भावः इति तत्र उक्तं। मनोरौवा ऐ चेति उदात्त इति ङीबिति चानुवर्तते, तदाह मनुशब्दस्येति। यानि सूत्रार्थः अग्रे द्रष्टव्यः वर्तते। एतावान् विषयः अस्माभिः गते पाठे चर्चितः। अयञ्च 24तमः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे सम्पन्नः। समीचीनम्। अधुना नैव 23तमः पाठः गतपाठः आसीत्। अधुना 24तमः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे भवति आरब्धः। तत्र कथयति मनुशब्दस्येति मूले सूत्रार्थः द्रष्टव्यः। मनुशब्दस्य औकारादेशः स्यात्। व्याख्याता अग्रे कथयति उदात्तैकारश्च वेति। उदात्तैकारश्च वेति मूले उक्तं खलु स्यात् उदात्तैकारश्च वा इति। तत्र मनु इति शब्दः भवति। व्याख्याता कथयति औकारः उदात्तः ऐकारः वा स्यात् इत्यर्थः। नाम अत्र एतेन औ इत्यपि भवति ऐ इत्यपि भवति। गतसूत्राभ्यां तु अस्माभिः तत्र ऐ इति आदेशः एव तत्तत् शब्दस्य दृष्टः। अत्र तु औ इति आदेशोऽपि भवति, ऐ इति आदेशोऽपि भवति। समीचीनम्। अतः अग्रे उक्तम् उदात्तैकारः इति समासनिर्देशात् उदात्तः इति औकारेण न सम्बध्यते इति सूचितम् इति। उदात्तैकारः इति उक्तं खलु। उदात्तश्चासौ ऐकारश्च उदात्तैकारः नाम इति एवं नाम सूत्रार्थकरणवेलायां समासः कृतः इति कृत्वा समासनिर्देशसामर्थ्यात् उदात्तत्वम् अथवा उदात्तः इति यः विषयः अस्ति सः औकारेण न सम्बध्यते इति सूचितम् इति तत्र विशेषेण एवं रीत्या समासयुक्तं विग्रहं प्रदर्श्य व्याख्यात्रा इदं सूचितम्। अग्रे उक्तम् एतच्च वृत्तिपदमञ्जर्योः स्पष्टम् इति।
नाम वृत्तौ अपि पदमञ्जर्यामपि इदं स्पष्टीकृतं वर्तते। काशिकायाः प्रसिद्धव्याख्याद्वयं भवति, वयं जानीमः। तत्रापि एषः विषयः उक्तः वर्तते इति भावः। ततः कथयति चकारात् ङीप् एकारौकाराभ्यां समुच्चीयते इति। च ग्रहणसामर्थ्यात् अत्र ङीप् इत्यस्य अनुवर्तनं स्वीक्रियते इति भावः। तदाह ताभ्याम् इति मूले उक्तं खलु। ताभ्यां सन्नियोगशिष्टः, काभ्याम् ऐ नाम औ इति ऐ इति एताभ्यां च सन्नियोगशिष्टः ङीप् इति च तत्र भवति इति भावः। अग्रे उक्तं ततश्च तदुभयाभावपक्षे ङीप् अपि नेति लभ्यते। नाम यदा औत्वम् इदं न भवति मनुशब्दस्य, ऐत्वम् इदं न भवति मनुशब्दस्य, तदा ङीप् अपि न भवति इति भावः। नाम एतद्द्वयसन्नियोगशिष्टः एव ङीप् इति। नाम यदा एतयोः तत्र विधानं कर्तव्यं भवति तदैव ङीप् भवति, अन्यथा ङीप् अपि न भवति इति भावः। कुतः कथयति सन्नियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति परिभाषावशादिति भावः। यस्य विधानस्य योगे सति विधानान्तरं यद्विहितं भवति तस्य विधानस्य निवृत्तिः भवति चेत् तर्हि विधानान्तरस्यापि निवृत्तिः भवति। यदि तस्य विधानस्य प्रवृत्तिः भवति तर्हि विधानान्तरस्यापि निवृत्तिः भवति। अत्रापि तथैव ऐत्वम् औत्वम् ऐत्वं च अस्ति यदि तर्हि एव ङीप्, औत्वम् ऐत्वं च यदि नास्ति तर्हि ङीप् अपि न इति भावः। कथयति इयं तु परिभाषा पूतक्रतोरै च इति सूत्रभाष्ये स्थिता। नाम अस्मिन् सूत्रभाष्ये एषा परिभाषा तत्र पठिता वर्तते इति। एवं खलु। अस्तु, एतावता अस्माभिः सूत्रार्थः दृष्टः। अधुना कानि अत्र भवन्ति उदाहरणानि तानि अपि पश्यामः। मनोः स्त्री मनायी, मनावी, मनुः इति त्रीणि रूपाणि भवन्ति। मनायी, मनावी, मनुः। अतः तदेव मनु इत्यस्य स्थाने यदा औ इति आदेशं कुर्मः अलोन्त्यपरिभाषया अन्त्यस्य स्थाने भवति खलु। नैव ऐ इति आदेशं कुर्मः तदा मनै ई ङीप् अपि भवति खलु। आयादेशः भवति मनाय ई पक्षे तदेव औ यदा भवति तदा मनौ ई आवादेशः भवति मनाव् ई मनावी। तदनन्तरं मनुः, नाम यस्मिन् पक्षे औत्वं न भवति ऐत्वं न भवति तदा ङीप् अपि न भवति मनुः इति तथैव तिष्ठति। अतः मनोः स्त्री मनायी इत्यपि भवति, मनावी इत्यपि भवति, मनुः इत्यपि भवति इति अवगन्तव्यम्। अग्रे अस्मिन् सूत्रे एतावानेव विशेषः अस्ति। व्याख्यात्र किञ्चित् उच्यमानम् अस्ति, पश्यामः। मनायीति इत्यत्र कथयति यद्वै किञ्च मनुरवदत् इत्यादौ मनुशब्दः नित्यादिर्नित्यम् इत्याद्युदात्तः। एतद् स्वरप्रकरणस्य सूत्रमस्ति। नित्यादिर्नित्यम् इत्यनेन आद्युदात्तत्वं भवति। धान्ये नित् इत्यतः निदित्यनुवृत्तौ षृ सृ स्निह इत्यादिना मनेः उप्रत्ययविधेः, मन् धातुः उप्रत्ययः विधीयते। नाम मनुशब्दस्य तत्र सिद्धिः उच्यमाना वर्तते। यद्वै किञ्च मनुरब्रवीत्, अत्र मनुशब्दः कथं सिद्ध्यति इति उच्यमानं वर्तते।
इत्यादि नित्यम् इत्यनेन आद्युदात्तत्वं भवति। धान्येन इति औणादिकसूत्रात् नित्यति अनुवर्तते। अतः क्व अनुवर्तते? श्रुस्निह इत्यादि सूत्रं प्रति अनुवर्तते। अतः एतेन सूत्रेण तत्र मन् धातोः उप्रत्ययविधानं भवति। ततश्च शिष्टस्वरेण नकारात् उकारः अनुदात्तः। मनु इति शब्दे नकारात् परतः यः उकारः भवति सः उदात्तः भवति, अनुदात्तः भवति। तस्य स्थाने उदात्तः ऐकारः, नाम तस्य अनुदात्तस्य मनुशब्दस्य उकारस्य स्थाने उदात्तः ऐकारः। तस्य आदेशः ङीप् च इति भावः। तस्य आयादेशः, तस्य आय इति आदेशः अपि च ङीप् भवति इत्युच्यते। मनावि अत्र औकारः अनुदात्तः एव इति उच्यते। औकारः यः वर्तते सः तु अत्र अनुदात्तः एव वर्तते, यतोहि ऐ इत्यनेन एव सः उदात्तत्वं सम्बध्यते इति कश्चन सिद्धान्तः। अत्र दीक्षितेनापि अपि च व्याख्यात्रा अपि प्रायः प्राचीनानां पन्थाः आश्रितः दृश्यते। उक्तं खलु एतच्च वृत्तिपदमञ्जर्योः स्पष्टम् इति। यदि भाष्ये अपि एतादृशम् उदात्तत्वम् उक्तं स्यात् विशेषेण, तर्हि निश्चयेन ग्रन्थकारः तत्र कथयति। तत्त्वबोधिनीकारः अपि एवमेव कथयन् अस्ति। किं कथयति पश्यन्तु। सः तु उपेक्षां कुर्वन् अस्ति। पश्यन्तु, समासनिर्देशेन एतद्दर्शयति उदात्तः इत्यनुवर्तमानं सम्बन्धानुवृत्तेः एकारेण सम्बध्यते न तु औकारेणापि इति। ततश्च ऐकारोकारौ उदात्तौ स्तः इति प्राचोक्तं वृत्तिपदं पदमञ्जर्यादिविरोधात् उपेक्ष्यमिति भावः। तर्हि तु बालमनोरमाकारः भिन्नं वदन् अस्ति, तत्त्वबोधिनीकारश्च भिन्नं वदन् अस्ति इति अस्ति। बालमनोरमाकारेण किमुक्तं नाम उदात्तैकारः इति समासनिर्देशात् उदात्तः इति औकारेण न सम्बध्यते इति सूचितम्। एतच्च वृत्तिपदमञ्जर्योः स्पष्टं, नाम वृत्तिपदमञ्जर्यां वृत्तौ नाम काशिकाग्रन्थे अपि च पदमञ्जरिव्याख्याने इदम् उक्तं वर्तते। एषः तु किं कथयति तत्त्वबोधिनीकारः, ततश्च ऐकारोकारौ उदात्तौ स्तः इति प्राग्भिः उच्यते, नाम प्राचीनैः उच्यते। तर्हि बालमनोरमायां तत्त्वबोधिन्यां च विरोधस्थलमिदमस्ति। तर्हि सत्यं कथं निर्णीतं स्यात्? सत्यस्य निर्णयाय अस्माभिः स्वयमेव काशिका द्रष्टव्या, काशिका अध्येतव्या। पदमञ्जरीव्याख्याने किम् उक्तं वर्तते तच्च अत्र अस्माभिः द्रष्टव्यं सम्यक्। ततः अग्रे कथयति, भवतु अग्रे गच्छामः। मनावि इति अत्रौकारः अनुदात्तः एव, नाम मनावि इति प्रयोगे। ततः मनुरिति तृतीयं रूपं मनुः इति अस्ति खलु, तद्विषये कथयति। ऐकारस्य औकारस्य च अभावे तत्सन्नियोगशिष्टः ङीबपि न इत्युक्तमेव, अतः ङीबपि न भवति इति उच्यते। एवं किल? अस्तु, एवं तर्हि एतावान् विशेषः एतत् सूत्रगतः अत्र अस्माभिः पठितः, ज्ञेयश्च ज्ञातः। अधुना अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं वर्तते वर्णादनुदात्तात्तोपधात्तोनः इति। तत्र सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि अत्र वर्णात् इति प्रथमं पदं भवति पञ्चम्यन्तम्।
अनुदात्तात् इति अपरं पदं भवति पञ्चम्यन्तम्। तोपधात् इत्यपि भवति पञ्चम्यन्तम्। ततः तः नः, तः इति भवति षष्ठ्यन्तं, नः इति भवति प्रथमान्तम्। एवम् अत्र पदविभागः अस्माभिः द्रष्टव्यः। एवं खलु। ततः तत्र किं किम् अत्र अनुवर्तते इत्यपि द्रष्टव्यं। व्याख्याता किं कथयति, वेति ङीबिति च अनुवर्तते। तत्र वा इति कस्मात् सूत्रात् अनुवर्तते इति चेत् विभाषा सपूर्वस्य इत्यत्र खलु विभाषा वर्तते। यतोहि मनोरो वा इति अस्ति खलु साक्षात् प्राक्तनमेव, ततः वा इति अनुवर्तते। ङीप् सङ्ख्याव्ययादेर्ङीप् इत्यतः ङीप् इति अस्ति एव। ततश्च तदेव अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् अजाद्यतष्टाप् इत्यतः च अतः इति अनुवर्तते एव। समीचीनम्। ततः अग्रे उच्यते व्याख्यात्र अनुदात्तात् इति वर्णात् इत्यस्य विशेषणं, नाम सूत्रे वर्णादनुदात्तात् अथवा अनुदात्तात् वर्णात् इति, वर्णात् इत्येतस्य अनुदात्तात् इति विशेषणं भवति। अतः तदन्तविधि व्याख्याता कथयति, तदन्तविधिरत्र भवति। अग्रे कथयति तोपधात् इत्यपि वर्णात् इत्यत्र अन्वेति। वर्णात् इत्यत्र एव तोपधात् इत्येतस्यापि सम्बन्धः वर्तते। तत्र विग्रहं कथयति तकारः उपधा यस्य सः तोपधः तस्मात् तोपधात् इति विग्रहः उच्यते। अग्रे कथयति तकारात् अकारः उच्चारणार्थः। एवं खलु सूत्रे तः इति मया प्रथमान्तम् उक्तं खलु, वर्णादनुदात्तात् तोपधात् एवम् एवं। तत्र तकारात् परतः यः अकारः अस्ति सः उच्चारणार्थः इति कथयन्नस्ति। वस्तुतः सूत्रार्थः कः, वर्णवाचीयः अनुदात्तान्तः तोपधः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा ङीप् स्यात् तकारस्य नकारादेशः। एतद् उच्चारणार्थकत्वं न सङ्गच्छते खलु, यतोहि तः इति षष्ठ्यन्तमस्ति खलु। तर्हि तु तकारात् अकारः उच्चारणार्थकः न वक्तव्यः, यतोहि षष्ठ्यां तत्र मूलशब्दः कः, त् इति। तस्य षष्ठीविभक्तेः एकवचने किं भवति, तः इत्येव खलु। अतः प्रत्ययस्य सः अकारः अस्ति, उच्चारणार्थकः नास्ति। आम्, नः इत्यत्र उच्चारणार्थकः वर्तते इति अवगम्यते, यतोहि तकारस्य स्थाने नकारः विधीयते, व्यञ्जनरूपः नकारः, अकारः तत्र नास्ति। तद् उदाहरणेषु भवतामपि स्फुटीभविष्यति, स्पष्टं भविष्यति। अतः तत्र यः तः इति पदे अकारः श्रूयमाणः वर्तते, सः प्रत्ययांशभूतः अकारः वर्तते। नकार व्याख्यात्र वस्तु तत्र वक्तव्यं नकारात् अकारः उच्चारणार्थः, तदेव विवक्षितं स्यात्, परन्तु लेखनदोषवशात् तद् इत्थमायातमिति भावयामि। नैव सम्यगेव कथयन्नस्ति। क्षणमेकं पश्यामः। वर्णादनुदात्तात् तोपधात् एवमेव अस्मिन् पदे, अस्य पदस्य खलु विषयः एषः प्रचलति, अतः क्षन्तव्यः, अहमेव भ्रान्तः।
यतोहि अग्रे वदिष्यति अपरः यः तः वर्तते तत्र तु षष्ठ्यन्तमेव तद् वक्ष्यति अग्रे व्याख्याता स्वयमेव वक्ष्यति। अतः तोपधात् इत्यत्र तः उपधा यस्य इत्युक्तं खलु, तस्मिन् पदे त इति शब्दः यः प्रयुक्तः तत्र अकारः उच्चारणार्थः वर्तते। सत्यं सत्यम् अङ्गीक्रियते। तत् मम एव अवगमने तत्र न्यूनता जाता, परन्तु अधुना स्पष्टः अस्ति विषयः। भवतां भ्रान्तिः उत्पादिता तदर्थं क्षन्तव्यः। अस्तु, पठनसमये तत् स्वाभावेन जायते। वस्तुतः त उपधायां यस्य इति विवक्षितं, तुपधम् इति विवक्षितं वर्तते, परन्तु अकारः तत्र उच्चारणार्थत्वेन आश्रितः वर्तते तावदेव। अग्रे कथयति वर्णात् इत्यस्य स्वं रूपं शब्दस्य शब्दसंज्ञा इति वर्णशब्दात् इति नार्थः। व ऋ ण इति अर्थः नास्ति कस्य वर्णशब्दस्य। कुतः, कथं ज्ञायते, कथं तत्र कश्चन निषेधः तत्र अस्ति वा? निषेधः न, परन्तु युक्तिः अस्ति। सूत्रकारस्य अत्र विधानमेव तत्र प्रमाणं भवति। कथम् उक्तं खलु, तोपधत्वा सम्भवात् इति। नाम तोपधत्वं नास्ति अतः कृत्वा, एवं खलु। अस्य तोपधत्वं नास्ति, तकारः उपधायां नास्ति। कस्य? वर्ण इत्येतस्य। अत्र तु णकारः उपधाभूतः वर्तते, अतः कथयति। किन्तु वर्णवाचिनः शब्दात् इत्यर्थः विवक्षितः। नाम तादृशाः श्वेत, रोहित, लोहित इत्यादयः ये वर्णवाचकाः शब्दाः वर्तन्ते, एवं खलु, तादृशाः तोपधाः शब्दाः अत्र विवक्षिताः वर्तन्ते इति भावः। कथयति वर्णात् इत्येतत् प्रातिपदिकात् इत्येतस्य विशेषणं, नाम वर्णात् इति प्रातिपदिकात् इत्येतस्य विशेषणं भवति, एवं खलु। तदन्तविधिः अधुना कथयति स्पष्टं। तः इति षष्ठी एवं तकारस्य इत्यर्थः। न इति नकारात् अकारः उच्चारणार्थः, एवं खलु। नकारः इत्यर्थः, न वर्णः एव इति। तदाह वर्णवाचीत्यादिना इति। तत्र सूत्रार्थः द्रष्टव्यः। व्याख्याता अग्रेपि इङ्गितं कुर्वन् अस्ति। तदन्तात् अनुपसर्जनादिति मूले द्रष्टव्यं। वर्णवाची यः अनुदात्तान्तः, सम्यक्। तोपधः नाम वर्णवाचकः शब्दः अपेक्षितः, समीचीनम्। अनुदात्तस्वरान्तः च सः भवतु, समीचीनं। तोपधः च सः भवतु, तस्य उपधायां तकारवर्णः भवेत्, त इति व्यञ्जनं भवेत् उपधाभूतं। तदन्तात् अनुपसर्जनात्, तादृशात् प्रातिपदिकात्, तदपि प्रातिपदिकम् अनुपसर्जनम् अपेक्षितम्। अनुपसर्जनात् प्रातिपदिकात् वा तादृशात् अनुपसर्जनात् प्रातिपदिकात्, नाम तादृशं यद् अनुपसर्जनं प्रातिपदिकं वर्तते तस्मात् वा ङीप् स्यात्। वा इत्यस्य अन्वयः ङीप् इत्यत्र वर्तते। ङीप् स्यात् इति एकं कार्यम्। अपरं कार्यं किं? तकारस्य नकारादेशश्च, यः तत्र तकारः वर्तते तस्य तकारस्य स्थाने नकारादेशोऽपि भवति इति उच्यते। अतः एनी एता, रोहिणी रोहिता इति इमानि रूपाणि तत्र सिद्ध्यन्ति, सम्यक्। तत्र कथयति व्याख्याता, अनुपसर्जनात् इत्यनुवृत्तं वर्णान्ते अन्वेति, न तु वर्णात् इत्यत्र इति भावः। तदन्तात् अनुपसर्जनात् इति, समीचीनम्।
उदाह्रियते। एनि एता इति। व्याख्याता कथयति श्वेता इत्यर्थः। एवं खलु। परन्तु इतः प्राक्तनपङ्क्तौ किमुक्तम्? अनुपसर्जनादिति अनुवृत्तं वर्णान्ते अन्वेति। वर्णवाची यः अनुदात्तान्तः तोपदः तदन्तात् अनुपसर्जनात्, न तु वर्णात् इति। नाम वर्णवाचकात् शब्देनान्वेति, परन्तु वर्णान्ते अन्वेति, वर्णस्य अन्ते अन्वेति। तर्हि वर्णस्य अन्ते विद्यमानः भागः एव अनुपसर्जनः अपेक्षितः, वर्णः नापेक्षितः इति वा? अथवा तद्वर्णान्तः यः शब्दः तत्र अनुपसर्जनत्वम् अपेक्षितम् इति वा इति व्याख्यातुः अस्य व्याख्यानस्य अग्रे स्पष्टता कदाचित् स्यात्। तत्त्वबोधिन्यां तु एतन्न उच्यते। यतोहि अनुपसर्जनं प्रातिपदिकं खलु अपेक्षितं। सूत्रार्थकरणे किमुक्तं? वर्णवाची यः अनुदात्तान्तः तोपधः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा प्रातिपदिकात् ङीप् स्यात् इति। तदन्तात् अनुपसर्जनात् इति। तर्हि नाम वर्णान्ते विद्यमानः कश्चन वर्णविशेषः अनुपसर्जनः भवति इति न खलु, समग्रं प्रातिपदिकम् अनुपसर्जनभूतं भवति खलु। अतः वर्णस्य अन्ते अनुपसर्जनात् इत्यस्य अनुवृत्तिः अथवा तत्र अस्मिन् विशिष्टा काचित् विवक्षा स्यात् या अग्रे उच्येत यदि, तर्हि द्रक्ष्यामः। भवतु, सद्यः उदाहरणसिद्धिं कुर्मः। एनि एता कथयति श्वेता इत्यर्थः। कथयति एतशब्दात् ङीप्, एत इ, तकारस्य नकारश्च। यः तत्र एत इत्यस्य शब्दस्य तकारः वर्तते, तस्य तकारस्य स्थाने नकारोऽपि भवति। अतः एन इ ङीम्बभावे टावेव। अस्तु, एन इ इत्यवस्थायां यस्य चेत्यनेन अकारलोपः भवति। एन इ एनि इति रूपं भवति। विकल्पेन खलु एषः एते ङीम्नत्वे। अतः यस्मिन् पक्षे इमे ङीम्नत्वेन भवतः तस्मिन् पक्षे तत्र टाब् एव भवति इति भावः। अतः एत आ एता इत्येव तत्र रूपं भवति। ततश्च नत्वं तु न भवति ङीपा सन्नियोगशिष्टत्वात्। नाम ङीप् परतः एव नत्वम् उक्तं। यदि ङीप् नास्ति तर्हि नत्वमपि नास्ति। कुतः? सन्नियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति परिभाषायाः बलात्। सा च परिभाषा व्याख्यात्रा स्मारिता। कथयति एतशब्दः श्वेतपर्यायः इति कल्पसूत्रव्याख्यातारः धूर्तस्वामी भवस्वामी रुद्रदत्तप्रभृतयः याज्ञिकाः ते कथयन्ति। कश्चन धूर्तस्वामी वर्तते, कश्चन भवस्वामी वर्तते, कश्चन रुद्रदत्तः वर्तते। एते केचन सन्ति जनाः, विद्वांसः, कल्पसूत्राणां व्याख्यातारः। ते एतशब्दं श्वेतपर्यायं कथयन्ति। अतः तेषाम् अत्र उद्धरणपूर्वकम् अथवा स्मरणं कृतवान् व्याख्याता। यद्यपि कोशाः अपि द्रष्टुं शक्यन्ते एतशब्दस्य कः अर्थः वर्तते इति। वर्णवाचकः शब्दः अपेक्षितः खलु। अतः अग्रे रोहिणी रोहिता इति उदाहरणान्तरमस्ति। कथयति रोहितशब्दः रक्तवर्णपर्यायः। रक्तवर्णार्थे अयं रोहित इति शब्दः प्रयुज्यते। अग्रे उक्तं ङीपीणत्वे रोहिणीति। रोहित इ इत्यवस्थायां तत्र तकारः यः वर्तते
तस्य तकारस्य स्थाने नकारः भवति, ङीप् भवति। अपि च रोहित इति शब्दे यः तकारः तस्य नकारः। का स्थितिः जाता? रोहिण इ णत्वं भवति अटकुवाङ्मनम् इत्यनेन। रोहिण इ यस्येति च रोहिण् इ रोहिणी। सुप्रत्ययः हल्ङ्यादिन तस्य लोपः रोहिणी इति रूपं भवति। व्याख्याता कथयति तदभावे टाप्, यस्मिन् पक्षे ङीप् न भवति तस्मिन् पक्षे टाप् भवति इति भावः। अतः रोहिता इति रूपं पक्षे भवति इति भावः। रोहिणी रोहिता। अग्रे कथयति अनुदात्तान्तत्वं गमयितुमाह। इदानीं कदाचित् सः विषयः स्पष्टः स्यात् यः व्याख्यात्रा उक्तः। कः? तत्र अनुपसर्जनादित्यनुवृत्तं वर्णान्ते अन्वेति न तु वर्णात् इत्यत्र। अस्तु पश्यामः। अनुदात्तान्तत्वं गमयितुमाह वर्णानाम् इति उक्तं खलु। वर्णानां तणतिनितान्तानाम् इत्युच्यते, एवं खलु। न अस्मिन् विषये सः विषयः अत्र न सम्बध्यते प्रायः। यः व्याख्यातः उक्तः पूर्वं, कः विषयः उक्तः आसीत् तदेव। अनुपसर्जनात् इत्यनुवृत्तं वर्णान्ते अन्वेति न तु वर्णात् इत्यत्र। अस्तु, एतत् फिट् सूत्रं वर्तते। किं? वर्णानां तणतिनितान्तानाम् इति। यतोहि सूत्रेण किमुक्तं? सूत्रस्य अपेक्षा का अस्ति? अनुदात्तात् इत्युक्तं। नाम अनुदात्तत्वमपि तस्य अपेक्षितम् अस्ति इत्युच्यते। कथयति तत्र नाम तान्त इत्यत्र तकारादकारः उच्चारणार्थः। अस्मिन् सूत्रे फिट् सूत्रे वर्णानां तणतिनितान्तानाम् इति तान्तानाम् इत्यत्र त अन्ते येषां ते तान्ताः, अत्र अकारः उच्चारणार्थः भवति। किमुक्तं? तणतिनित् इत्यन्तानाम् आदिरुदात्तः इत्यर्थः इति अस्य फिट् सूत्रस्य अर्थः भवति। फिट् सूत्राणि च अस्माभिः अग्रे पठिष्यन्ते, अथवा मध्ये मध्ये एवं प्रयोजनवशात् तेषां श्रवणमपि भविष्यति। कथयति एतः शोणः शितिः पृश्निः पृषत् इति क्रमेण उदाहरणानि। त इत्यस्य तान्तस्य नाम त इति तकाराकारसङ्घातयुक्तः यः त अस्ति तस्य उदाहरणम् एतः इति। ण इत्यस्य शोणः, ति इत्यस्य शितिः, नि इत्यस्य पृश्निः, त इत्यस्य पृषत्। एतेषां सर्वेषाम् आद्युदात्तत्वम् एतेन फिट् सूत्रेण भवति। कथयति प्रकृते एतशब्दे एकारस्य रोहितशब्दे ओकारस्य च उदात्तत्वे अनुदात्तं पदमेकवर्जम् इति शिष्टस्वरेण अवशिष्टानाम् अनुदात्तत्वात् अन्तानुदात्तत्वम् इत्यर्थः। एवं खलु। अन्तानुदात्तत्वम् अत्र लभ्यते इति भावः। अनुदात्तं पदमेकवर्जं तस्य क्वचित् अस्माभिः पूर्वमपि ईषदेव चर्चा कृता। विस्तरेण तु अग्रे यथा प्रकरणं तस्य पठनं करिष्यते। ततः अग्रे उक्तं ननु अनुपसर्जनात् इति अनुवृत्तस्य श्रुतवर्णविशेषणत्वमेव युक्तम्। इदानीं कश्चन अन्यः विषयः अत्र उच्यमानः वर्तते। अनुपसर्जनात् इत्यस्य श्रुतविशेषणत्वमेव उक्तं, न तु तदन्तविधिलभ्यवर्णान्तविशेषणत्वम् इत्यतः। पश्यन्तु, इदानीं तस्य विषयस्य स्पष्टता भविष्यति। यत् पूर्वमुक्तं खलु मध्ये किं तत्र अनुपसर्जनात् इति अनुवृत्तं वर्णान्ते अन्वेति न तु वर्णादित्यत्र इति भावः। तद् मयापि मध्ये मध्ये पुनः पुनः किमर्थम् उक्तं?
अवश्यमत्र काचित् विशिष्टा विवक्षा अस्ति। तद् मूले अपि तत्र उच्यमानं वर्तते अत्रापि। पुनः एताम् अवतरणिकां पठामः। अनुपसर्जनात् इति अनुवृत्तं श्रुतस्य वर्णविशेषणत्वमेव युक्तं। श्रुतवर्णविशेषणत्वमेव उक्तं। वर्णवाचकः यः शब्दः वर्तते तस्यैव विशेषणत्वेन अनुपसर्जनात् इति भवतु। न तु तदन्तविधिलभ्यवर्णान्तविशेषणत्वं वर्णान्तस्य एव विशेषणत्वं भवतु इति न। एवं खलु? इत्यत आह अतः कथयति। किं कथयति? त्र्यण्येति इति। त्र्यण्यया शलल्या त्र्यण्यया शलल्या इति कथयति। त्र्यण्या इति अस्ति। अस्मिन् मूले पाठः स्फुटः नास्ति। त्र्यण्या इति तत्र व्याख्याता अग्रे अत्र कथयिष्यति एव। कथयति त्रीणि एतानि श्वेतानि अवयवसंस्थानानि यस्याः इति बहुव्रीहौ त्र्येत शब्दः। त्रीणि एतानि यस्याः सा त्र्यण्या इति भवति। सम्यक्। तर्हि तत्र लौकिकविग्रहः अयमेव। अलौकिकविग्रहः त्रिजस् एतजस्। तत्र तदेव बहुव्रीहि समासः भवति। प्रातिपदिकसंज्ञा सुलुक् त्र्येत यण भवति त्र्येत इति शब्दः सिद्धः भवति इति भावः। कथयति तत्र एतशब्दस्य वर्णवाचिनः उपसर्जनत्वात् ङीम्नत्वे न स्याताम्। एवं खलु? एतशब्दः यः वर्तते, वर्णवाचकः यः एतशब्दः वर्तते, तस्य तु उपसर्जनत्वं वर्तते। कुतः? अन्यपदार्थप्रधानत्वात् वा न वा? अतः ङीप्नत्वेपि तत्र न स्यातां। ङीपपि न भवेत्, नत्वमपि न भवेत्। अनुपसर्जनात् इत्यस्य वर्णान्तविशेषणे तु, परन्तु यदा अनुपसर्जनात् इत्यस्य वर्णान्तविशेषणत्वं स्वीक्रियते तदा तु त्र्येतशब्दस्य अनुपसर्जनत्वान्न दोषः इति भावः। तर्हि सः तत्र कस्यचित् शब्दस्य कश्चन शब्दः तत्र अपेक्षितः। यः वर्णवाचकः वर्तते तस्य अन्ते विद्यमानः एव तत्र नाम तस्य अन्ते विद्यमानस्य एव तत्र अनुपसर्जनत्वम् अपेक्षितम् इति यदा अर्थः उच्यते तदा तु प्रकृते वर्णान्तविशेषण नाम प्रकृते नाम अनुपसर्जनत्वात् नाम वर्णस्य अन्ते विद्यमानस्य अनुपसर्जनत्वात् तत्र ङीप्नत्वे भवतः। परन्तु तदेव अनुपसर्जनात् इत्यस्य वर्णान्तविशेषणत्वे तु त्र्येतशब्दस्य अनुपसर्जनत्वान् न दोषः इति भावः। एवं खलु? नाम त्र्येतशब्दस्य अनुपसर्जनत्वात् नाम त्र्येतशब्दे यः एत इति शब्दः वर्तते तस्य तु अनुपसर्जनत्वम् अस्ति एव इति विवक्षा अस्ति अत्र इति चिन्तयामि। अतः दोषः न भवति। अतः ङीपनत्वे अत्रापि भवतः इति भावः। अतः त्र्येत इ नत्वं नत्वम् इ च इति भवति। त्रीणि इति भवति। त्रीणि इत्यस्य तत्र तृतीयान्तं तर्हि इदं रूपं वा इति त्रीण्या इति। एवं खलु? यतोहि ङीप्नत्वयोः उभयोः अत्र विधानं प्रतिपाद्यमानमस्ति किल। एवम् इदं तृतीयान्तमेव वर्तते। त्रीणि यथा भवति भवत्या त्रीणि त्रीण्या इति भवति तद्वत् समीचीनम्। अतः तत्र तदेव नाम प्रकृते
अनुपसर्जनात् इत्यस्य सम्बन्धः वर्ण इत्यनेन सह नास्ति, परन्तु वर्णान्तशब्देन वर्तते। वर्णवाचकः यः शब्दः तदन्तः इत्यनेन सह तत्र अनुपसर्जनात् इत्येतत् पदं विशेष्यते। अन्यपदार्थत्वेन तत्र त्रेण इति यः शब्दः वर्तते सः अन्यपदार्थसमये तस्यापि अनुपसर्जनत्वं वर्तते, परन्तु वर्णान्तः सः शब्दः वर्तते। अतः अनुपसर्जनभूतः वर्णान्तः अस्ति चेदपि तस्मादपि ङीप्रणत्वं भवतु। एतत् कृत्वा केवलस्य वर्ण इति शब्दस्य स्थाने एव तत्र वर्ण इत्यनेन सह एव अनुपसर्जनात् इति न सम्बध्यते। अपि च यत्र केवलः वर्णवाचकः एव शब्दः वर्तते तत्र तु तर्हि तद् व्यपदेशिवद्भावेन वर्णान्तत्वं प्रतिपादनीयं भवेत्, येन एनि एता रोहिणी रोहिता इत्यादीनि अपि रूपाणि यथा लभ्येरन् तथा। समीचीनम् इति भावः। अग्रे कथयति शलल्या इति कथयति शल्यकाख्यमृगविशेषस्य अङ्गरूहा सूची शलली याज्ञिकप्रसिद्धः इति। शलली तदेव मृगविशेषः भवति खलु। अस्माकं तत्र प्रान्तभाषायां शैल् इत्यपि कथयन्ति। कण्टकवत् भवति, नाम सूच्यः भवन्ति पृष्ठभागे, ताभिः सूचिभिः प्रहरति अपि सा। अतः तस्यां तथा रीत्या त्रीणि एतानि दृश्यन्ते अथवा श्वेतानि। तस्याः सूच्यामेव तथा वर्णवैविध्यं भवति। स्थलत्रये श्वेतत्वं दृश्यते। अतः सा त्रीणी शलली भवति, तया त्रीण्या शलल्या इति। एवं रीत्या तत्र यागादिषु प्रयोगः दृश्यते। तत्र यागादिकर्तृभिः कथं तत्र प्रतिपादनम् अथ कस्मिन् प्रसङ्गे तस्याः स्मरणं क्रियते इति तु द्रष्टव्यम्। अस्तु, अग्रे गृह्यं तत्र मूले किमुच्यते अग्रे त्रीणि एतानि यस्याः इति बहुव्रीहिः तज्जातम् अनुदात्तात् किं श्वेता। ततः पूर्वमेव उक्तं खलु त्रीण्या शलल्या इति गृह्यम् इत्युक्तं खलु। कथयति गृह्यन्ते सङ्गृह्यन्ते औपासनाग्निसाध्यकर्माण्यत्र इति व्युत्पत्त्या आपस्तम्भ आश्वलायनादिप्रणीतकल्पसूत्रविशेषः उच्यते गृह्यम् इत्यनेन। गृह्य सूत्राणि कल्पसूत्रविशेषाणि इति एवम् अत्र उक्तानि वर्तन्ते। नाम एवं रीत्या तत्र उक्तं वर्तते इति भावः। सम्यक्। अस्तु, नाम तत्रत्यम् इदम् उदाहरणमिति अर्थः तावदेव। अग्रे त्रीण्या इति णत्वम् आर्षं, नाम अत्र भिन्नपदत्वं वर्तते खलु। त्रि इति भिन्नं पदं वर्तते, एनि इति भिन्नपदं जातं। तर्हि अखण्डपदत्वाभावात् अट्कुवाङ्नं व्यवायेपि इत्यनेन तु प्रकृते णत्वं न प्राप्तं भवति इति कृत्वा अत्र आर्षत्वेन नाम सूत्राणाम् आर्षग्रन्थत्वात् अथवा आर्षत्वेन अत्र णत्वं साधनीयम् अथवा वक्तव्यम् इति भावः। त्रीण्या इति णत्वम् आर्षं तावदेव। कथयति यजुर्वेदे तु त्रिएण्या शलल्या निवर्तयेत इति पठितम् तत्र उच्यते। ततः कथयति तत्र त्रीणि एतानि श्वेतानि यस्याः इति विग्रहः। क्व त्रिएण्या इति कथयति यणभावो नाम त्रिएण्या इत्यत्र यण न जातः किल। णत्वञ्च आर्षमिति वेदभाष्ये भट्टभास्करः नाम भट्टभास्करः कश्चन भाष्यकारः। अतः सः अत्र यणः अभावं णत्वञ्च आर्षत्वेन कथयति इति भावः। सम्यक्। ततः अग्रे कथयति ननु
वर्णानां तणतिनितान्तानामिति भिट्सूत्रं श्रुतं खलु। इति श्वेतशब्दस्य आद्युदात्तत्वात् शिष्टस्वरेण अनुदात्तान्तत्वम् एव। एवं खलु, यतोहि ताणतिनितान्तानां, यतोहि तान्तः खलु अयमपि शब्दः, एवं खलु। इति श्वेतशब्दस्य, श्वेत इति यः शब्दः वर्तते, श्वेतशब्दविषये इदानीम् उच्यमानः वर्तते। आद्युदात्तत्वात् शिष्टस्वरेण अनुदात्तान्तत्वम् अस्ति एव इत्यत आह घृतादीनामिति मूले उच्यते। घृतादीनाञ्च इति फिड्सूत्रं वर्तते। कथयति इति अन्तोदात्तत्वं नैव, ततः पूर्वं प्रत्युदाहरणमारब्धं वर्तते खलु, तद्द्रष्टव्यं। किम् अनुदात्तात् किं श्वेता इत्यस्ति, तदनन्तरमेव अत्र पक्षः यः आरब्धः तस्य अवगमनं भवेत्। ननु इत्यतः यः पक्षः आरब्धः, अनुदात्तात् इति मूले आदौ प्रत्युदाहरणं चिन्तयामः, ततः ननु इत्यतः व्याख्यां प्रति अनुसरामः। तत्र उक्तं खलु श्वेता, अर्थात् श्वेतशब्दः यः वर्तते सः शब्दः अनुदात्तान्तः नास्ति इति कृत्वा प्रकृते ङीप्नत्वे अपि न भवतः इत्युच्यते। सम्यक्। अतः तत्र अग्रे उक्तं पूर्वपक्षः अधुना पठनीयः। नाम ननु वर्णानां तणतिनितान्तानां, नाम तान्तत्वमस्ति खलु, अतः श्वेतशब्दस्य आद्युदात्तत्वात्, नाम आद्युदात्तत्वमस्ति, शिष्टस्वरेण अनुदात्तान्तत्वम् अस्ति एव खलु। प्रथमः स्वरः उदात्तः जातः, तर्हि अनुदात्तं पदमेकवर्जमित्यनेन अनुदात्तान्तत्वमत्र लभ्यते एव खलु। इत्यतः आह किमाह घृतादीनामिति, घृतादीनाञ्च इति। तत्र उक्तम् इति अन्तोदात्तोऽयं फिट्सूत्रमेव वर्तते। तेन अन्तोदात्तत्वमस्य वर्तते, विशेषविधानसामर्थ्यात् फिट्सूत्रात् अस्य अन्तोदात्तत्वं वर्तते। अस्य अन्ते विद्यमानः अनुदात्तः नास्ति। अनुदात्तः नास्ति यदि वर्णादनुदात्तातोपधातोनः इत्यपि न प्रवर्तते, अतः ङीप्नत्वेन भवतः, अतः श्वेता इत्येव रूपं भवति, न तु श्वेनी इति अपि। अतः श्वेतशब्दविषये तत्र अस्माभिः अवधानवद्भिः भाव्यम्। कथयति अत एव इत्यादि, नाम अत एव शितिः स्त्री इत्युच्यते। नाम अजाद्यतष्टाप् अत इत्येव एवमेव, नाम अदन्तादेव वर्णवाचकः शब्दः अपि अस्ति यदि, तर्हि सः अकारान्तः एव अपेक्षितः इति भावः। कथयति अजाद्यतष्टाप् इत्यस्मात् अतः इति अनुवर्तते एव इत्यर्थः, नाम तस्मात् अतः इत्यस्य अनुवृत्तिः भवत्येव इति भावः। सम्यक्। ततः शितिः स्त्री, कथयति शिती धवलमेचकौ इत्यमरः, नाम धवलार्थे अयं शब्दः, नाम वर्णवाचकः एव अयं शब्दः वर्तते। शिती धवलमेचकौ इति। अतः प्रकृते शिति इति यः शब्दः वर्तते सः शब्दः इकारान्तः वर्तते। वर्णवाचकः अस्ति, सत्यम्, अङ्गीकुर्मः। तोपधोऽपि वर्तते, तदपि सत्यम्, अङ्गीकुर्मः। परन्तु प्रकृते तत्र अकारान्तः नास्ति, अयं शब्दः इकारान्तः अस्ति, अतः ङीप्नत्वेपि न भवतः। अन्यथा अत्रापि शिनी इति अनिष्टं रूपं भवति स्म, तत्तु नापेक्षितं। समीचीनम् इति कश्चन अयं विशेषः अत्र वर्तते। इदानीम् अग्रे पश्यामः। अग्रे वार्तिकमेकं वर्तते। वार्तिकं व्याख्याता इङ्गितं करोति, पिशङ्गीति मूले उक्तं, पिशङ्गादुपसङ्ख्यानम् इति। कथयति लघावान्ते, पूर्वम् एकं फिट्सूत्रं श्रुतं खलु,
लघावान्ते द्वयोश्च बह्वशो गुरुः इति कथयति। इति पिशङ्गशब्दस्य मध्योदात्ततया, तस्य अर्थः पूर्वमुक्तः एव खलु। एवं खलु अन्ते एकस्मिन् लघौ सति द्वयोर्वा लघोः सतोः पूर्वः बह्वच्कस्य गुरुः, नाम बह्वच्कः यः शब्दः तस्य यः गुरुः सः उदात्तः स्यात् इति अर्थः उक्तः खलु। अतः कथयति, नाम लघावान्ते इति पिशङ्गशब्दस्य मध्योदात्ततया शिष्टस्वरेण अनुदात्तान्तत्वे अपि तोपधत्वाभावात्, अनुदात्तान्तः अस्ति अयं शब्दः, परन्तु तोपधः नास्ति। पिशङ्ग इत्यत्र गकारः वर्तते उपधः भूतः। तोपधत्वाभावात् अप्राप्तः ङीप् उपसङ्ख्यायते इति। नाम अत्र ङीप् यः अस्ति सः न प्राप्तः, तस्य उपसङ्ख्यानम् एतेन वार्तिकेन क्रियते इति भावः। सम्यक् कथयति। अन्यतो ङीष् इति वक्ष्यमाण ङीषोपवादः स्वरे विशेषः इति। अन्यतो ङीष् इति अग्रे वक्ष्यते, तस्य अपवादः अयम्, अत्र ङीप् भवति। ङीपि ङीषि च पित्सितोः भेदकारणात् स्वरे विशेषः भवति, तावदेव। अतः विकल्पेन भवति अयं ङीप्। अतः ङीपः पक्षे पिशङ्गी इति भवति, तदभावे पिशङ्गा इति भवति स्त्रीत्वविवक्षायां। समीचीनम्। अग्रे पुनः अत्र वार्तिकमस्ति एकम्, असितपलितयोर्न इति कथयति। वार्तिकमेतत्, वार्तिकस्य पदच्छेदः असितपलितयोः न, असितश्च पलितश्च असितपलितौ तयोः, असितपलितयोः। व्याख्याता कथयति अर्थं, वार्तिकस्य अर्थं कथयति। असितशब्दस्य कृष्णवाचकतया, पलितशब्दस्य श्वेतवाचकतया च वर्णादनुदात्तातोपधातोनः इति प्राप्ते ङीप्नत्वे निषिध्येते इति। इति प्राप्तौ सत्याम् अत्र ङीप् अपि च नत्वम् इति उभयमपि निषेधं प्राप्नोति इति भावः। सम्यक्। एवं खलु। तर्हि निषेधः जातः, अतः तत्र तोपधत्वमस्ति, सर्वमस्ति, सर्वापि योग्यता सूत्रस्य कृते या अपेक्षिता सा सर्वापि एतयोः शब्दयोः वर्तते, तथापि न भवतः। अतः टाबेव भवति, नाम एतद्वार्तिके निषेधकथनसामर्थ्यात् टाबेव भवति, असिता पलिता इति रूपं सिद्धं भवति। समीचीनम्। अग्रे अत्र वार्तिकं वर्तते पुनः, छन्दसि क्नमेके इत्यस्ति। छन्दसि इति सप्तम्यन्तं वर्तते। क्नम् इति प्रथमान्तं वर्तते। एके इति प्रथमाबहुवचनान्तं वर्तते। सङ्ख्यावाचकत्वं नास्ति अत्र एकशब्दस्य, अन्यार्थः वर्तते, अन्ये इति अर्थः। अतः प्रकृते तत्र बहुत्वं शक्यते, द्वित्वं बहुत्वं वा शक्यते। सङ्ख्यावाचकः यदि एकशब्दः सः तु एकवचनान्तः एव नित्यतया इति उक्तमेव। व्याख्याता कथयति, असितपलितयोः तकारस्य ङीप् संनियोगेन क्नादेशम् अन्ये आचार्याः इच्छन्तीत्यर्थः। ङीप् संनियोगेन क्नादेशं, सा च आदेशः तस्य अन्ते भवति, अन्त्यस्य स्थाने भवति इति भावः। एवं खलु। असिक्नीति उदाहरणं ददाति, कथयति। असितशब्दात् ङीप्, असित इ तकारस्य क्नादेशे, तकारस्य स्थाने क्न इति आदेशः भवति। पररूपे असि क्न अ, अतो गुणेन पररूपं भवति। असि क्न, यस्य चेति अकारलोपः, तदुक्तमेव। क्न इति नकारान्त एव आदेशः इत्यन्ये। केचन अत्र क्न इति नकारान्तः एव आदेशः वर्तते इति केचन कथयन्ति, परन्तु असि क्न इ इत्यवस्थायां पुनः यस्य चेत्यनेन नकारोत्तरवर्तिनः अकारस्य लोपः भवति। असि क्न इ असि क्नी इति रूपं भवति।
सम्यक्। अत्र सन्ति इतोपि विचाराः अग्रिमम् उदाहरणं च वर्तते, तद् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य 24तमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।